हरिः ॐ नमस्ते गणपतये त्वमेवं प्रत्यक्षं तत्त्वमसि त्वमेवं केवलं कर्तासि त्वमेवं केवलं धर्तासि त्वमेवं केवलं हर्तासि त्वमेवं सर्वं खल्विदं ब्रह्मासि त्वां साक्षात् आत्मासि नित्यं ऋचं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानवशिष्यम् औपश्चात्तात औपुरस्तात्तात औचोत्तरात्तात औदक्षिणात्तात अवचोधात्तात अवाधरात्तात सर्वतो मा पाहि पाहि समन्तात त्वं वाङ्मयस्वचिन्मयः त्वमानन्दमयस्त्वं ब्रह्मामयः त्वां सच्चिदानन्दाद्वितीयोऽसि त्वां प्रत्यक्षं ब्रह्मासि त्वां ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वयैलयमिष्यति सर्वं जगदिदं त्वयैलयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम गणादिपूर्वमुच्चार्य वणादितदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः श्रायन्तरूपम् बिन्दुरुत्तररूपम् नादः सन्ध्यानां संहिता सन्धिः सैसा गणेशविद्या गणकऋषिः निचिद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशाङ्कुशधारणिम् अभयं वरदं हस्ते बिभ्राणामो
मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पै सुपूजितं भक्तानुकम्प्यं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्टयादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनावरः नमो वातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः एतद् अथर्वशीरो युधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतः सुखमेध्यते स पञ्चमहापातककोपपातकात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायः प्रातः प्रमुज्यनो पापो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहादास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं कामधीते तमनेन साध्येत अनेन गणपतिमभिकिञ्चति स वाग्मी भवति चतुर्थामनुपश्यति स विद्यावान् भवति इदम् अथर्ववाक्यम् ब्रह्माद्याचरणं विद्यात न बिभेति कदाचनेति यो धूपाङ्कुरैर्जयति स वैष्णवपमो भवति यो लार्जैर्जयति स यशोवान् भवति सह मेधावान् भवति यो मोदकसहस्रेण जयति स वाञ्छितफलवाप्नोति यः साज्यसमभिर्जयति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् सम्रज्ञ हित्वा सूर्यवर्चसि भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद भवति स सर्वविद भवति य एवं वेदः ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजयत् सविर्यजयति।